ॐ बन्धूककाञ्चननिभं रुचिराक्षमालां पाशाङ्कुशौ च वरदां निजबाहुदण्डैः बिभ्राणमिन्दुसकलाभरणं त्रिनेत्रमर्धाम्बिके शमनिशं वपुराश्रयामि। ॐ राजौवाच विचित्रमिदमाख्यातं भगवन् भवता मम देव्याश्चरितमाहात्म्यं रक्तबीजवधाश्रितं भूयश्चेक्षाम्यहं श्रोतुं रक्तबीजे निपातिते चकार शुम्भो यत्कर्म निशुम्भश्चातिकोपनः। ऋषिरुवाच चकारकोपमतुलं रक्तबीजे निपातिते शुम्भासुरो निशुम्भश्च हतेष्वन्येषु चाहवे हन्यमानं महासैन्यं विलोक्यामर्षमुद्वहन् अभ्यधावन्निशुम्भोऽथ मुख्यया सुरसेनया तस्याग्रतस्तथा पृष्ठे पार्श्वं योश्च महासुराः सन्दष्टौष्ठपुटः क्रुद्धा हन्तुं देवीमुपाययुः आजगाम महावीर्यः शुम्भोऽपि स्वबलेर्वृतः निहन्तुं चण्डिकां कोपात् कृत्वा युद्धं तु मातृभिः ततो युद्धमतीवासीत् देव्या शुम्भनिशुम्भयोः शरवर्षमतीवोग्रं मेघयोरिव वर्षतौः चिक्षेदास्तांश्चरांस्ताभ्यां चण्डिका स्वशरोत्करैः ताडयामास चाङ्गेषु शस्त्रोघैरसुरेश्वरौ निशुम्भो निशितं खड्गं चर्मचादाय सुप्रभम् अताडयन्मुग्निं सिंहं देव्या वाहनमुत्तमं ताडिते वाहने देवी चुरप्रेणासिमुत्तमं निशुम्भस्याशु चिक्षेद चर्मचाप्यष्टचन्द्रकं छिन्ने चर्मणि खड्गे च शक्तिं चिक्षेपसोऽसुरः तामप्यस्यद्विधा चक्रे चक्रेणाभिमुखागतां कोपात्मातो निशुम्भोऽथ शूलं जग्राहदानवः आयातं मुष्टिपातेन देवी तच्चाप्यचूर्णयत् आविद्याथ गदां सोऽपि चिक्षेप चण्डिकां प्रति सापि देव्या त्रिशूलेन भिन्ना भस्मस्त्वमागता ततः परशुहस्तं त मायान्तं दैत्यपुङ्गवम् आहत्य देवी बाणौघैरपातयत भूतले तस्मिन्निपतिते भूमौ निशुम्भे भीमविक्रमे भ्रातर्यतीव संक्रुद्धः प्रयतो हन्तुमम्बिकां सरथस्थस्तथात्युच्चैर्गृहीत परमायुधैः भुजैरष्टाभिरतुलैर्व्याप्याशेषं बभौ नभः तमायान्तं समालोक्य देवी शङ्खमवादयत् ज्याशब्दं चापि धनुषश्चकारातीव दुस्सहं पूरयामास ककुभौ निजघण्टास्वनेन च समस्तदैत्यसैन्यानां तेजोवधविधायिना ततः सिंहो महानादेत् स्याजिते महामदैः पूरयामास गगनं गां तथैव दिशो दिश ततः काले समुत्पत्य गगनौष्मामताडयत् कराभ्यां तन्निनादेन प्राक्स्वनास्ते तिरोहिताः अट्टाट्टहासमशिवं शिवदूती चकारः तैः शब्दैरसुरास्त्रेषु शुम्भः कोपं परं ययौ दुरात्मांस्तिष्ठतिष्ठेति व्याजहाराम्बिका यदा तदा जयेत्यभिहितं देवैराकाशसंस्तैः शुम्भेनागत्य या शक्तिर्मुक्ता ज्वालातिभीषणा आयान्ति वह्निकूटाभा सा निरस्ता महोल्कया सिंहनादेन शुम्भस्य व्याप्तं लोकत्रयान्तरं निर्घातनिः स्वनो घोरो जितवानावनीपते शुम्भमुक्ताङ्क्षरान् देवी शुम्भस्तत्प्रहिताङ्क्षरान् चिच्छेद स्वशरेरुग्रहे शतशोथसहस्रशः ततः सा चण्डिका क्रुद्धा शूलेनाभिजगानतं स तदा विहतो भूमौ मूर्छितो नीपपातः ततो निशुम्भः सम्प्राप्य चेतनामात्तकार्मुकः आजघान शरीर्देवीं कालीं केसरिणं तथा पुनश्च कृत्वा बाहूना मयुतं दशनेश्वरः चक्रायुधेन दितिजश्छादयामास चण्डिकां ततो भगवती क्रुद्धा दुर्गा दुर्गार्तिनाशिनी चिक्षेद तानि चक्राणि वषडैः सायकांश्च तान् ततो निशुम्भो वेगेन गदामादाय चण्डिकाम् अभ्यधावत वै हन्तुं दैत्यसेनासमावृतः तस्यापतत एवाशो गदां चिक्षेद चण्डिका
खड्गेन शितधारेण स च शूलं समाददे शूलहस्तं समायान्तं निशुम्भममरार्दनं हृदि व्याधशूलेन वेगावृद्धेन चण्डिका भिन्नस्य तस्य शूलेन हृदि यान्निःसृतोपरः महाबलो महावीर्यस्तिष्ठेति पुरुषो वदन् तस्य निष्क्रामतो देवी रहस्यस्वनवत्ततः शिरश्चिच्छेद खड्गेन ततो सावपतद्भुवि ततः सिंहश्च खादोग्रं दंष्ट्राक्षुण्ण शिरोधरान् असुरांस्तांस्तथा काले शिवदूते तथा परान् कौमारी शक्तिनिर्भिन्नः केचिन्नेषुर्महासुराः ब्रह्माणि मन्त्रपूतेन तोये नान्ये निराकृताः माहेश्वरी त्रिशूलेन भिन्ना पेतुस्तथा परे वाराही तुण्डघातेन केचिच्चूर्णीकृता भुवि खण्डं खण्डं च चक्रेण वैष्णव्यादानवः कृताः वज्रेण चेन्द्रिहस्ताग्रविमुक्तेन तथा परे केचिद्विनेषुरसुराः केचिन्नष्टा महाभवात् भक्षिताश्चापरे काले शिवदूतीं मृगाधिपैः। ओम जय जय मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये सत्याः सन्तु तत्सत् श्री जगदम्बार्पणमस्तु।